श्री आदित्य द्वादश नाम स्तोत्र। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृत प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृत प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृत प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृत प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम
द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः
नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव
सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः
तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं
दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति।
एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पंचहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति।